इदम् पर्याकुले मनसि वाचि परिस्खलन्त्याम् आवर्तगर्त इव चक्षुषि घूर्णमाने कस्तेऽभिधास्यति शिवे ममतामवस्थाम् काले दयस्व कथयामि तवाधुनैव भक्तिं करोतु नितरां सुरजातिमात्रे ग्रामीणजन्तुरिव पौरजनेषु लोकः अन्यत्र देवि भवदीयपदारविन्दात् आकृष्यमाणमपि मे हृदयं न याति अङ्गीकुरु त्वमवधीरय वा वयं तु दासास्तवेति वचसैव जयेम लोकान् एतावतैव सुकरो ननु विश्वमातः उद्दण्डदण्डधर किङ्करमौलिभङ्गः वेदान्तवाक्यजनितं विमलं विचारैः आसाद्य बोधमनुचिन्तनतो परोक्षम् मुक्तिं व्रजन्ति मनुजा इति सूक्तिमाद्याम् आलम्ब्य कस्तरितुमर्हति शैलकन्ये एकैकवेदविषयाः कति नाम शाखाः तासां शिरांसि कति नाम पृथग्विधानि अर्थावबोधविधुरोक्षरलाभ एव केषां नृणां कथिभिरस्तु शरीरबन्धैः न्यायाः परस्परविभिन्नदिशः सहस्रम् उच्चावचानि च भवन्त्युपबृंहणानि एवं स्थिते गिरिसुते निगमोपलानां तात्पर्यसारमवधारयितुं क्षमः कः अस्त्वक्षरग्रहविधिर्जनुषां सहस्रैः आपाततो भवतु नाम ततोऽर्थबोधः दुर्वादिकल्पितविकल्पतरङ्गसान्द्रान् दुष्पूर्वपक्षजलधीन् कथमुत्तरेयुः ब्रह्मेति शक्तिरिति बन्धविमोचनीति मायामयीति मदनान्तकवल्लभेति सप्ताष्टशब्दपरिवर्तनमात्र एव सामर्थ्यमावहति शास्त्रपरिश्रमः